ओं मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुश्चत्वारिंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् चतुश्चत्वारिंशे पाठे वयं तत्र सर्वादौ विभाषाप्रकरणे तीयस्य ङित्सूपसङ्ख्यानम् इति वार्तिकं पठितवन्तः। नाम विभाषायाः प्रकरणे अस्मिन् नाम तत्रापि सर्वनामसंज्ञायाः विभाषासम्बद्धं यदिदं प्रकरणं तस्मिन् प्रकरणे तीयप्रत्ययान्तस्य तत्र विकल्पेन सर्वनामसंज्ञा वक्तव्या यदि तीयप्रत्ययान्तात् तस्मात् परतः स्वौज् स्मौट् इत्यादिषु कश्चन ङित् प्रत्ययः भवति। ङे ङसि ङस् ङि एते चत्वारः ङितः भवन्तीति अस्माभिः ज्ञातं। ततश्च द्वितीय अपि च तृतीय इति शब्दयोः द्वयोः तीयप्रत्ययान्तयोः येषु ङित्सु परेषु विकल्पेन सर्वनामसंज्ञया रूपद्वयं सर्वत्रापि दृष्टम्। द्वितीयाय द्वितीयस्मै, द्वितीयस्मात् द्वितीयात्, द्वितीयस्मिन् द्वितीये एवमेव तृतीयशब्दस्यापि रूपाणि तत्र दृष्टानि। तत्रैव अस्माभिः विशिष्टः सिद्धान्तः यः ज्ञातः सः एवं यत् तत्र अर्थवदग्रहणेनानर्थकस्य ग्रहणमिति परिभाषायाः उपस्थित्य पटुजातीय इति शब्दे अपि अन्ते यद्यपि तीय इति शब्दः श्रूयते तथापि अत्र तीयशब्दः सः अनर्थकः, सार्थकः न। कुतः? यतोहि पटुजातीय इत्यत्र जातीयर् इति प्रत्ययः वर्तते, तस्य जातीय इति अवशिष्यते। जातीय इति समग्रस्य प्रत्ययस्य कश्चन अर्थः वर्तते। तत्र तस्य एकदेशभूतः यः तीय इति तस्य तु यः कोऽपि अर्थः नास्ति। यत्र तु केवलः तीय इति प्रत्यय एव विहितः तस्य तु सार्थकत्वं वर्तते। अतः अर्थवतः एव ग्रहणम् अत्र विकल्पेन सर्वनामसंज्ञार्थं तीयस्य भविष्यति, न तु अनर्थवतः ग्रहणं। यश्च अनर्थवान् जातीय इत्यस्य एकदेशः तीय इति भवति। जातीय इति समग्रस्य प्रत्ययस्य अर्थवत्वं वर्तते, परन्तु सः तु न सः तु न वार्तिके परिगणितः। वार्तिके तु तीयस्य ङित्सूपसङ्ख्यानम् इत्युक्तं, न तु जातीयस्य ङित्सूपसङ्ख्यानम् इत्युक्तं। समीचीनं। ततः परम् अस्माभिः तत्र नाम तदेव द्वितीय तृतीय इति एतावत् अकारान्तपुल्लिङ्गशब्देषु सर्वनामसंज्ञायाः विशेषः दृष्टः। ततः पुनः वयं सामान्येषु अकारान्तपुल्लिङ्गेषु या विशिष्टा व्यवस्था अवशिष्यते सा व्यवस्था अस्माभिः इदानीं पठितुम् अग्रे आरब्धा वर्तते। तत्र अग्रिमं सूत्रमस्माभिः पठितं। तत्र जरायाः जरसन्न्यतरस्याम् इति। जरा इत्यस्य शब्दस्य स्थाने जर्स् इति आदेशः भवति। कदा? यदा जरा इति शब्दात् परतः अजादिः विभक्तिः काचित् भवति। एकविंशतिः विभक्तयः अस्माभिः पठिताः सुवौजस् अमौक्षस् इत्यादयः। तिङामपि विभक्तिसंज्ञा भवति, तदपि अस्माभिः पठितं, परन्तु तस्य प्रयोजनं तु अग्रे स्फुटीभविष्यति। ततश्च तत्र
ततः पूर्वं यद्यपि नाम अस्य सूत्रस्य पठनात् पूर्वं यद्यपि अस्माभिः निर्जरशब्दस्य सिद्धिः कृता। निर्गता जरा यस्मात्, सः निर्जरः इति बहुव्रीह्याश्रयणपक्षे। अतिक्रान्तः जरां नैव, निष्क्रान्तः जरायाः इति तत्पुरुषसमासाश्रयणपक्षे अपि निर्जरशब्दः अकारान्तः साधितः। तत्र गोस्त्रियोरुपसर्जनस्य इत्यनेन जरा इत्यत्र निर्जरा इत्यवस्थायां जरा इत्यत्र यः आकारः तस्य ह्रस्वविधानं क्रियते। तथा निर्जरा इति शब्दः तत्र सिद्धो भवति। ततः सस्यऋत्विसर्गे सति निर्जरः इति रूपं च तत्र उपलब्धं भवति। समीचीनं। ततश्च तत्र शङ्कितम् आशङ्कितं पूर्वपक्षिणा यद्भोः द्विवचने तावत् औ प्रत्यये परतः अजादिः विभक्तिः सः का औ इति। तत्र जराशब्दस्य स्थाने जरस् भवति इत्युच्यते जरायाः जरसन्यतरस्याम् इत्यनेन सूत्रेण। परन्तु अत्र जराशब्दः नास्ति खलु, निर्जर इति शब्दः वर्तते खलु। नाम जरा इत्यस्य ह्रस्वविधानानन्तरं निर्जर इति शब्दः खलु वर्तते। सूत्रे तु जरायाः जरसन्यतरस्याम् इत्युक्तं, न तु निर्जरस्य जरसन्यतरस्याम् अथवा निर्जराः जरसन्यतरस्यां, निर्जरायाः जरसन्यतरस्याम् इति तु न उक्तं। तर्हि कथं वा अत्र निर्जर इति शब्दे जरशब्दस्य स्थाने जरसादेशः भवता आरभ्यमाणः वर्तते निर्जरसौ निर्जरसः इत्यादीनां रूपाणां सिद्ध्यर्थम् इत्याक्षिप्तं। तस्य च आक्षेपस्य परिभाषायाः उपस्थापनेन उत्तरं दत्तं। पदाङ्गाधिकारे तस्य च तदन्तस्य च इति तत्र उक्तं। पदाङ्गाधिकारे तस्य च अपि च तदन्तस्य च ग्रहणं भवति इति परिभाषा पठिता। नाम नाम जरायाः जरसन्यतरस्याम् इति विधानम् अङ्गाधिकारे वर्तते। अतः अङ्गाधिकारे यस्मात् अथवा यस्य यद्विधानम् उक्तं तस्य तु भवत्येव तदन्तस्यापि भवति। यथा अत्र जराशब्दस्य जरस इत्यादेशः उक्तश्चेत् जरान्तस्यापि निर्जर इति शब्दस्यापि जरस् इति आदेशः अर्हति भवितुम्। एवं परिभाषायाः अर्थः अस्माभिः पठितः। गतपाठस्य अन्ते तद् परिभाषायाः अर्थत्वेन पङ्क्तिः आसीत् इत्थं व्याख्यायाः। पदाधिकारे अङ्गाधिकारे च यस्य यद्विहितं तत्तस्य तदन्तस्य च भवति इत्यर्थः इत्युच्यते। समीचीनम्। इति एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च अजन्तपुल्लिङ्गप्रकरणस्य तत्र 44 पाठः गतपाठः प्रवृत्तः। अधुना तावत् 45 पाठः प्रकरणस्य अस्य भवति तत्र आरब्धः। तत्र पदाङ्गाधिकारे तस्य इति परिभाषायाः एव विचारं पुरस्कृत्य वयम् इदानीम् अग्रे गच्छन्तः स्मः। व्याख्याता अग्रे कथयति। जरसादेशश्चायम् अङ्गाधिकारस्थत्वात् जराशब्दस्य तदन्तस्य च भवति इति। नाम तद् जरायाः जरसन्यतरस्याम् इति योऽयं जरसादेशः सः जरसादेशः अङ्गाधिकारे वर्तते। अङ्गाधिकारश्च अङ्गस्य इति षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रादारभ्य सप्तमाध्यायस्य समाप्तिं यावत् भवति इति अस्माभिः पूर्वं पठितं। यस्मात् प्रत्यये विधिस्तदादिप्रत्ययेऽङ्गम् इत्यतः पूर्वमेव अङ्गस्य इति अधिकारसूत्रं तत्र पठितम् आसीत्। भवन्तः स्मरेयुः गतपाठे च अपि अस्माभिः तत्र स्मारितम्। समीचीनम्। तर्हि तत्र उच्यते अग्रे
नाम जराशब्दस्य तदन्तस्य च भवति। तदन्तः कः? नाम जराशब्दान्तः कः शब्दः अस्माभिः स्वीकृतः वर्तते? निर्जरशब्दः। तत्र अन्ते जरा इत्येव आसीत् खलु, तस्यैव ह्रस्वः खलु कृतः अस्माभिः गोस्त्रियोरुपसर्जनस्य इत्यनेन, अतः सः अत्र गृह्यते इति भावः। कथयति जरसौ इत्यादौ तु व्यपदेशिवद्भावेन तदन्तत्वं बोध्यम् इति। नाम यत्र केवलः जराशब्द एव वर्तते, तस्य स्थाने जरस् इति आदेशः कर्तव्यः, परन्तु पदाङ्गाधिकारे तस्य च तदन्तस्य च इति कथयामः खलु। नाम निर्जरशब्दः नास्ति, केवलं जराशब्दः एव अस्ति। तर्हि तस्य च तदन्तस्य च इत्युच्यते खलु। तर्हि जरसौ इति जरसौ इत्यत्र जरस औ इत्यवस्थायां जरस् इति शब्दः कस्य अन्ते वर्तते? कस्यापि अन्ते नास्ति खलु। तर्हि तत्र व्यपदेशिवद्भावेन सः शब्दः स्वस्य एव अन्ते भवति। एवं खलु। आद्यन्तपदे कस्मिन् इति अभिप्रायात् अयं च व्यपदेशिवद्भावः असकृत् अस्माभिः पूर्वं चर्चितः वर्तते। एवं खलु। तत्र अचोन्त्यादिति इति वा भवतु, इदुतुबधस्य च प्रत्ययस्य इति वा भवतु। अतः तत्र जरसौ इत्यादावपि जरसादेशः अयं, नाम प्रत्ययग्रहणे पदाङ्गाधिकारे तस्य दन्तस्य इति परिभाषायाः उपस्थित्यां सत्यामपि व्यपदेशिवद्भावं पुरस्कृत्य सिद्ध्यति इत्यर्थः। सम्यक्। अग्रे कथयति यद्यपि जरायाः इत्यस्य अङ्गविशेषणत्वादेव, एवं खलु, जरा इति शब्दः अङ्गम् इत्यस्य विशेषणत्वेन स्वीक्रियते, तर्हि उच्यते अङ्गविशेषणत्वादेव तदन्तविधिः सिद्धः। नाम तदन्तविधिः अत्र सिद्धो भवति। अतः तदेव येन विधिस्तदन्तस्य जरा इति शब्दस्वरूपं तच्च अङ्गम् इत्यनेन सह विशेष्यते, अतः तत्र जरान्तस्यापि ग्रहणं भवति। नाम येन विधिस्तदन्तस्य इत्यनेन एव अयमर्थः लब्धः भवति। कः? पदाङ्गाधिकारे तस्य तदन्तस्य च। अतः पदाङ्गाधिकारे तस्य तदन्तस्य च इत्यनया परिभाषया यदुच्यमानं वर्तते तत्तु प्रकृते तदेव अङ्गविशेषणत्वादेव येन विधिस्तदन्तस्य इत्यनेनैव खलु सिद्ध्यति। विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य इत्यनेनैव खलु सिद्ध्यति। तर्हि तत्र उच्यते तथापि येन विधिः इत्यस्य प्रपञ्चभूतेयं परिभाषा इत्यदोषः। नाम येन विधिस्तदन्तस्य इत्यस्याः परिभाषायाः एव प्रपञ्चभूता परिभाषा। नाम तस्य येन विधिस्तदन्तस्य इति सूत्रपरिभाषायाः एव प्रपञ्चभूता, नाम तस्याः एव अनुवादभूताः अथवा व्याख्यानपरकभूता एषा परिभाषा। उभयोः भेदः नास्ति इति अदोषः। इति कृत्वा अत्र दोषो नास्ति। नाम द्विरुक्तिदोषः अत्र न मन्तव्यः। कुतः? येन विधिस्तदन्तस्य इति परिभाषायाः एव पदाङ्गाधिकारे तस्य दन्तस्य च इति परिभाषा अनुवादरूपः भवति इति भावः। सम्यक्। अतएव अग्रे कथयति अतएव पदम् अङ्गं च विशेष्यं विशेषणेन च तदन्तविधिः इति प्रौढमनोरमायाम् उक्तम्। पदम् अङ्गं च विशेष्यं, पदाधिकारे पदं विशेष्यं भवति, अङ्गाधिकारे अत्र अङ्गं विशेष्यं भवति। एवं खलु। अतः तत्तच्छब्दस्वरूपमादाय यथा प्रकृते जरा इति शब्दः वर्तते, तेन सह तत्र विशेष्यविशेषणभावं समुत्पाद्य प्रकृते तदन्तविधिरेव भवति इति तत्र प्रौढमनोरमा इत्याख्ये ग्रन्थे अपि उदग्रन्थे अपि श्रीमता भट्टोजिदीक्षितेन तथा उक्तम् इति। समीचीनं। ततः तत्र अग्रे कथयति ननु जराशब्दान्तस्य विधीयमानः जरसादेशः निर्जरशब्दस्य कृत्सनस्य स्यात् अनेकाल्त्वात्
इत्याक्षिप्य समाधत्ते। एवं खलु वानव। इदानीं जरा इति शब्दस्य आदेशः उच्यमानः वर्तते। कः? जरस् इति आदेशः। समीचीनं। जरस् इति तादृशः आदेशः वर्तते यः अनेकाल् वर्तते, एकाल् तु नास्ति। एवं किल? तर्हि तत्र अनेकाल्शित् सर्वस्य इत्यनया परिभाषया समग्रस्यापि जरान्तस्य, जरान्तः कः वर्तते? निर्जरशब्दः। कुतः? निर्गतात् जरा यस्मात् निर्जरा, जरा इत्यस्य एव खलु ह्रस्वः कृतः। अतः मूलावस्थायां तु जराशब्दः एव तत्र आसीत् इत्यतः जराशब्दान्तः निर्जरशब्दः इत्युच्यते। परन्तु अनेकाल् असौ आदेशः कः? जरसादेशः। अतः अनेकाल्शित् सर्वस्य यदि या परिभाषा अस्माभिः पूर्वं पठिता, तस्याः परिभाषायाः प्रवृत्त्या समग्रस्य निर्जर इति शब्दस्य स्थाने एषः जरसादेशः स्यात्। एवं खलु? तदेव अस्यां पङ्क्तौ यः आक्षेपः कृतः कृत्सनस्य स्यात्। कृत्सनशब्दस्य अर्थः समग्रस्य स्यात्, नाम समग्रस्यापि निर्जरशब्दस्य स्यात्। परन्तु तथा अपेक्षा अस्ति वा? न खलु। निर्जरशब्दस्य समग्रस्यापि स्थाने यदि जरस इति आदेशः जातः, तर्हि निर्जरसौ इति प्रयोगः कथं? तर्हि तु जरसौ इत्येव प्रयोगः भवेत्। स तु नेष्टः, इष्टस्तु निर्जरसौ इत्येव प्रयोगः। इत्याक्षिप्य समाधत्ते, नाम एवं रीत्या आक्षेपं कृत्वा समाधत्ते। आक्षेपः कः? मूले पश्यन्तु। अनेकाल्त्वात् सर्वादेशे प्राप्ते। नाम तदेव अनेकाल्शित् सर्वस्य इत्यनेन सर्वादेशः अत्र प्राप्तः, तस्मिन् सर्वादेशे प्राप्ते इत्यर्थः। एवं खलु? अग्रे कथयति। निर्दिश्यमानस्यादेशाः भवन्ति इति परिभाषा अस्ति। पूर्वं क्वचित् व्याख्यायां प्रसङ्गवशात् श्रुता, मूले अधुना पठ्यमाना वर्तते। ध्यानेन पठनीया, यतः अग्रे प्रायः पदे पदे तत्र तत्र आवश्यकता भविष्यति। तर्हि समाधानं किं? निर्दिश्यमानस्यादेशाः भवन्ति इति समाधानं वर्तते। कथम् एतेन समाधानम् इति चेत् तदर्थं परिभाषायाः अर्थः खलु ज्ञेयः भविष्यति। अर्थः कः? आदौ पदच्छेदः द्रष्टव्यः। निर्दिश्यमानस्य षष्ठीविभक्तेः एकवचनान्तं रूपं भवति। यस्य निर्देशः क्रियमाणः वर्तते तस्य निर्दिश्यमानस्य आदेशाः इति तत्र प्रथमान्तं, प्रथमाविभक्तेः बहुवचनान्तं भवन्ति। भूधातोः लटि प्रथमपुरुषस्य बहुवचने भवन्ति इति क्रियापदं तत्र भवति इत्यर्थः। सम्यक्। तत्र कथयति अग्रे। निर्दिश्यमानस्य आदेशः अर्थात् प्रत्यक्षनिर्दिश्यमानस्य एव इत्यर्थः। प्रत्यक्षतया यः निर्दिष्टः वर्तते तस्य एव आदेशाः भवन्ति, न तु अन्येषां। कथयति। अनया परिभाषया जराशब्दस्य एव जरसु, नाम यः साक्षात् सूत्रे नामग्राहं निर्दिष्टः वर्तते, यस्य उच्चारणं कृत्वा साक्षात् निर्दिष्टं वर्तते, तस्य स्थाने एव आदेशः भवति। अनेकाल्शित् सर्वस्य इत्यस्यापि अपवादपरिभाषा एषा वर्तते। एवं खलु? तर्हि सूत्रे कः शब्दः निर्दिष्टः वर्तते? जरा साक्षात् निर्दिष्टः वर्तते। जरायाः जरस् इति निर्दिष्टं वर्तते।
निर्जरशब्दस्य स्थाने इति नोक्तं वर्तते, जराशब्दस्य जरसु भवतु इत्युक्तं वर्तते। परिभाषया च उच्यते यत् सूत्रे अथवा कस्मिंश्चित् वचने साक्षात् निर्दिष्टं वर्तते तस्य स्थाने एव आदेशः भवति इति वक्तव्यम् इति अभिप्रायः। सम्यक्। अतः एव उक्तम् अनया परिभाषया जराशब्दस्य एव जरस्, नाम यः सूत्रे निर्दिष्टः जरा इति तस्य स्थाने एव जरस्, न तु समग्रस्य निर्जरशब्दस्य स्थाने जरस् इति आदेशः। कथयति जराशब्दः एव हि अत्र स्थाने प्रत्यक्षनिर्दिष्टः, प्रत्यक्षतया निर्दिष्टः यः कः सः स्थानी जरा इत्येव वर्तते सूत्रे, न तु निर्जर इति शब्दः वर्तते। तत्तु पदाङ्गाधिकारे तस्य दन्तस्य च इति निर्जरशब्दस्य स्थाने अपि प्राप्नोति जरसादेशः, परन्तु तत्रापि अनेकाल्त्वात् सर्वं समग्रस्य निर्जरशब्दस्य स्थाने अयं निर्देशः न, अपि तु केवलः यः निर्दिष्टः शब्दः जराशब्दः सूत्रे, तत्रापि निर्जरशब्दे यः जराशब्दः वर्तते तस्य स्थाने एव अयम् आदेशः इति अभिप्रायः। एवं खलु प्रत्यक्षतया सः निर्दिष्टः वर्तते, निर्दिश्यमानः नाम प्रत्यक्षतया सः निर्दिष्टः वर्तते इत्यर्थः, निर्दिश्यमानः वर्तते सूत्रे इत्यर्थः। एवं खलु तत्र कथयति जराशब्दान्तस्य तु निर्देशः, कथयति जराशब्दान्तस्य तु निर्देशः तदन्तविधिलभ्यत्वात् आनुमानिकः इति भावः। एवं खलु नाम जराशब्दान्तस्य निर्देशः तु अत्र तदन्तविधिद्वारा लब्धः वर्तते, पदाङ्गाधिकारे तस्य दन्तस्य चेति वा अथवा येन विधिस्तदन्तस्य इति वा इत्यनेन आनुमानिकः लब्धः वर्तते, साक्षात् नास्ति। साक्षात् निर्देशः, साक्षात् यस्य स्थाने जरस् इति आदेशः भवति सः तु कः? सः तु तत्र जरा इत्येव वर्तते इत्यर्थः। समीचीनम्। अतः निर्जर इत्यस्मिन् शब्दे अपि यः तत्र जरा इति शब्दः वर्तते तस्य स्थाने एव एषः जरस् इति आदेशः भविष्यति, न तु समग्रस्य निर्जर इति शब्दस्य। कुतः? निर्दिश्यमानस्य आदेशाः भवन्ति इति नियमेन। अग्रे उच्यते इयञ्च परिभाषा षष्ठीस्थाने योगा इति सूत्रसिद्धार्थकथनपरेति तत्रैव भाष्ये स्पष्टम्। एषा परिभाषा का? निर्दिश्यमानस्य आदेशाः भवन्ति इति तदेव षष्ठीस्थाने योगा इति सूत्रसिद्धार्थकथनं, नाम षष्ठीस्थाने योगा इत्यनेनापि इदमेव कार्यं क्रियते। तेन सूत्रेण एषः यः अर्थः सिद्धः भवति तस्य सिद्धार्थकथनस्य एव कथनं करोति एषा परिभाषा इति तत्रैव भाष्ये युक्त्या स्पष्टीकरणं कृतं वर्तते इति भावः। सम्यक्। तर्हि एतावता निर्दिश्यमानस्य आदेशाः भवन्ति इत्यनेन अस्माभिः किं प्राप्तम् इति चेत् तत्र निर्जर इत्यस्मिन् शब्दे यस्तावत् जरा इति शब्दः तस्य स्थाने एव जरस् इति आदेशः अत्र भवति, न तु समग्रस्य निर्जर इत्यस्य शब्दस्य स्थाने अयमादेशो भवति इति अभिप्रायः। सम्यक्। ततः अग्रे कथयति ननु निर्जरशब्दस्य जराशब्दान्तत्वाभावात्। एका समस्या परिहृता, अपरा समस्या उपस्थाप्यमाना वर्तते। केन? पूर्वपक्षिणा। सत्यं भोः, निर्जर इति शब्दस्य स्थाने भवद्भिः समग्रस्य स्थाने जरसादेशः न भवति इति प्रतिपादितं सम्यगेव। तत्र निर्दिश्यमानस्य आदेशाः भवन्ति इति परिभाषां पुरस्कृत्य भवन्तः प्रतिपादितवन्तः सम्यक्। परन्तु कथयति निर्जरशब्दस्य जराशब्दान्तत्वाभावात् कथमिह जरसादेशः? तत्र च भोः
निर्जरशब्दस्तु जराशब्दान्तः नास्ति खलु, तस्य अन्ते जराशब्दः नास्ति खलु, तस्य अन्ते तु जर इति शब्दः दृश्यते। आम्, जरा आसीत् परन्तु नास्ति खलु, जरा आसीत्, तस्य भवद्भिः पश्चात् ह्रस्वः कृतः, गोस्त्रीयोरुपसर्जनस्य इत्यनेन ह्रस्वः कृतः वा न वा? यद्यपि तत्र जरा आसीत् इति अङ्गीकुर्मः, परन्तु अधुना तु नास्ति खलु। निर्जर इति शब्दः समासकरणानन्तरं यदा साधितः तत्र तु इदानीं जरा इति शब्दः नास्ति, तत्र तु जर इति शब्दः वर्तते किल। अतः तस्य स्थाने कथं जरसादेशः इत्यत आह, अस्याः शङ्कायाः समाधानार्थमपि तत्र आह कथयति। किं तत्र परिभाषान्तरम् एकं वर्तते, किं मूले एकदेशेति, मूले पश्यन्तु, एकदेशविकृतस्य अनन्यत्वात्, जरशब्दस्य जरस् इति परिभाषायाः अर्थः अवगन्तव्यः। एकदेशविकृतस्य, एकः देशः विकृतः यस्य, सः एकदेशविकृतः, तस्य एकदेशविकृतस्य अनन्यत्वात्, न अन्यत्वात्, अनन्यत्वात्। जरशब्दस्य जरस्, जर इति शब्दस्य स्थाने जरसादेशो भवति इत्यर्थः, एवं खलु। तर्हि प्रकृते अपि जर इत्यस्य स्थाने भविष्यति, जरसादेशः भविष्यति, परन्तु परिभाषायाः अर्थः अवगन्तव्यः। नाम एकदेशविकृतस्य अनन्यत्वात्, परिभाषा वस्तुतः कथं भवति, एवं भवति, एकदेशविकृतमनन्यवत्, एवमस्ति एषा परिभाषा। अत्र प्रसङ्गवशात् स्मृता, मूले क्वचित् अन्यत्र पठिष्यते सङ्ख्यापूर्वकं, नाम सङ्ख्यानिर्देशपूर्वकम्। एकदेशविकृतमन्यवत् नाम एकदेशविकृतं यद् भवति तद् अनन्यवत् भवति, न अन्यवत् अनन्यवत्। अन्यवत् न भवति, तद्वदेव भवति, यस्य देशः विकृतः तद्वदेव भवति इति तत्र उद्धरणं ददाति। तद् उद्धरणं निदर्शनम् आदाय भवन्तः एतां परिभाषाम् इतोपि सम्यक्तया अवगमिष्यन्ति। किं कथयति, छिन्नपुच्छेषु छिन्नपुच्छे छिन्नेपि पुच्छे श्वाश्वैव, एवं खलु। नाम शुनकः भवति खलु, तस्य यदि पुच्छं कर्तयामः तर्हि सः शुनकः शुनकः एव भवति। तस्य पुच्छः यदि कथञ्चित् नष्टः अथवा छिन्नः जातः तर्हि तस्य शुनकस्य कृते वयं गर्दभं तु न कथयामः खलु, एषः गर्दभः, एषः भषति इति तु न कथयामः, एवं खलु। अथवा एषः अश्वः इति तु न कथयामः। तर्हि सः श्वा एव भवति। कथयति, न च अश्वः न च गर्दभः इति न्यायादिति भावः। सः अश्वः नास्ति, न च गर्दभः भवति, सः शुनक एव। तद्वद् अत्रापि निर्जराशब्दस्य एकदेशः खलु विकृतः, कः? सः अरूपेण परिवर्तितः जातः। किं लब्धं? निर्जर इति शब्दः लब्धः। तर्हि एषः निर्जर इति शब्दः निर्जरा इति वत् एव वर्तते, न तु सः कश्चन अन्यः सञ्जातः। एषः शुनकः एव वर्तते, गर्दभः अश्वो वा नास्ति, नाम तन्न्यायसङ्गत्य। अतः अत्र निर्जर इति शब्दे यः जरशब्दः अस्ति तस्य एकदेशविकृतन्यायाश्रयणेन जरशब्दस्य जरस आदेशः भवितुम् अर्हति। अतः निर्जरस् इति तत्र सिद्धं भवति। सम्यक्। अग्रे कथयति, निर्जरसौ निर्जरस इति कथयति, प्रथमा द्वितीययोः द्विवचने बहुवचने च रूपम् इत्युच्यते, एवं खलु। नाम तदेव औ इति परतः तत्र निर्जर इति शब्दः आसीत्, तत्र जर इत्यस्य स्थाने जरस् इति आदेशः कृतः, पदाङ्गाधिकारे तस्य दन्तस्य च इति परिभाषया निर्दिश्यमानस्य आदेशाः भवन्ति इति च परिभाषया, एकदेशविकृतमनन्यवत् इति च परिभाषया, परिभाषात्रयेण अत्र अस्य आदेशस्य प्रवृत्तिः जाता। तर्हि निर्जरस् औ निरजरसौ इति रूपं तत्र भवति। सम्यक्। बहुवचने निर्जरस्
मूलशब्दः तु निर्जर इति अकारान्तः एव, परन्तु जरशब्दस्य स्थाने जरस् इति आदेशः जराया जरसन्यतरस्यां कुतः अजादिः विभक्तिः परतः वर्तते अस् इति, अतः जसः अपि अस् इत्येव खलु अवशिष्यते इति कारणात्, अतः निर्जरस् अस् निरजरसस् सस्य रुत्वे विसर्गे सति निर्जरसः इति रूपद्वयम् इदं सिद्धं भवति। सम्यक् कथयति। अमि निर्जरसम् इत्युदाहार्यं, नाम अमि परतः, अमि यदा निर्जर इति शब्दात् यदा अं परतः भवति सोऽपि अजादिप्रत्ययः एव खलु, अतः जरसादेशे सति निर्जरस् अं निरजरसम् इति भवति। समीचीनम्। अग्रे कथयति। ननु तृतीया एकवचने कः प्रत्ययः भवति? टा, अजादिः खलु सः। द्विवचने बहुवचने तु अजादिः न भवति, अत्र तु भ्याम् अपि च भ्यस् भवति तृतीयायाम्, एवं खलु। तृतीया एकवचने, पञ्चमी एकवचने च, पञ्चमी एकवचने किं तत्र ङे इति प्रत्ययः भवति, एवं किल। कथयति। निरजर आ निरजर अस् इति स्थिते, एवं किल। इनातोः कृतयोः इनादेशः भवति। टा स्थाने इना, टाङ्सिसामिनात् स्याः। अपि च तत्र पञ्चमी एकवचने ङसि इति भवति, तस्य अस् इव अवशिष्यते, तस्य स्थाने कः आदेशः भवति? आत् इति आदेशः खलु भवति। इनातयोः कृतयोः कथयति। जरसादेशे निर्जरसिनः निरजरसाद् इति प्राप्तम्। आदौ जरसादेशः स्यात्, क्षन्तव्य, आदौ इनादेशः स्यात् चतुर्थी एकवचने, क्षन्तव्य तृतीया एकवचने टा स्थाने यथा रामेण इत्यत्र कुर्मः। पञ्चमी एकवचने च तत्र आत् इति आदेशः स्यात्, यतः रामशब्दात् कुर्मः, रामात् इत्यत्र कुर्मः। सम्यक्, एवं खलु। इनातोः कृतयोः जरसादेशे यतः इनादेशं कुर्मः आदादेशं कुर्मः तदापि एतद्विभक्तिद्वयम् अजादिरेव तिष्ठति खलु। नाम मूलतः अपि अजादिरेव आसीत्, टा इत्यस्य आ अवशिष्यते, ङसि इत्यपि मूलतः अजादिरेव अस् इति अवशिष्यते, अतः। परन्तु टा इत्यस्य स्थाने इनादेशः कृतश्चेत् अथवा ङसि इत्यस्य स्थाने आदादेशः कृतश्चेदपि अजादित्वं तु तथैव तिष्ठति खलु। तदेव कथयति। इनातोः कृतयोः जरसादेशः, नाम तदनन्तरं जरसादेशं कुर्मः यदि, तर्हि निरजरस इन निरजरसिन निरजरस् आत् निरजरसात् इति प्राप्तं। नाम एवं रीत्या तत्र रूपाणि प्राप्तानि भवन्ति इति तु तृतीया विभक्ति एकवचनविषये, चतुर्थी विभक्तेः च एकवचनविषये उक्तं वा न वा? अग्रे कथयति। आम्, तत्र तथा चतुर्थी एकवचने षष्ठ्येकवचने च निर्जर ए चतुर्थी विभक्तेः एकवचनं खलु, निर्जर अस् इति षष्ठी विभक्तेः एकवचनम् इति स्थिते यादेशः क्व भवति? चतुर्थी विभक्तेः एकवचने भवति ए स्थाने, अर्थात् ङे स्थाने। कथयति। यादेशे स्यादेशे च सति, स्थाने स्यादेशः भवति रामस्य इत्यत्र, रामाय इति चतुर्थी विभक्तौ यादेशः भवति इति पठितम् अस्ति। यादेशे च सति, एवं खलु। अजादिविभक्त्यभावात्, नाम यदा आदेशः अनयोः कृतः भवति, ये स्थाने यादेशः, ङस् स्थाने तत्र स्यादेशः, तदा आदेशानन्तरम् अजादित्वं न सम्भवति तेषां तयोः द्वयोः विभक्त्योः। कयोः? चतुर्थी एकवचनस्य अपि च षष्ठी एकवचनस्य। आदेशानन्तरं तत्र हलादित्वमेव सम्पद्यते, तदेव कथयति। अजादिविभक्त्यभावात्, नाम अजादिविभक्तित्वं न भवति।
कथयति जरसादेशाभावे, तथा चेत् जरसादेशः न भवति। कुतः? अग्रे अजादिविभक्तिरेव न भविष्यति इति कृत्वा निर्जराय निर्जरस्य इति प्राप्तं। तर्हि रामाय रामस्य इतिवत् निर्जराय निर्जरस्य इति रूपद्वयं प्राप्तं। तदाह किमाह इनादीन् इति पश्यन्तु मूले इनादीन् बाधित्वा परत्वाज्जरस् इत्युच्यते। नाम इनादीन् इन् इत्यनेन तद् टाङ्सिंसामिनात् स्याः इति स्वीकर्तव्यम्। एवं खलु? अपि च तत्र ङेर्यः टाङ्सिंसामिनात् स्याः सप्तमाध्यायस्य प्रथमपादस्य 12 सूत्रम् अस्ति इति स्मरन्तु। प्रथमे पादे अस्ति सप्तमाध्यायस्य, अस्ति अङ्गाधिकारे एव प्रथमं, परन्तु जरायाः जरसन्न्यत्रस्याम् इत्यस्मात् पूर्वम् अस्ति। सम्यक्। एवञ्च ङेर्यः इति 13 सूत्रं भवति प्रथमे एव पादे, सप्तमाध्यायस्य प्रथमे पादे 13 सूत्रं। जरायाः जरसन्न्यतरस्याम् इति द्वितीये पादे वर्तते। अपि च टाङ्सिंसामिनात् स्याः तत्तु उक्तमेव। नाम प्रथमाध्यायस्थम् एतत् सूत्रद्वयं भवति, टाङ्सिंसामिनात् स्याः ङेर्यः इति च। इदं तु द्वितीयपादस्थं वर्तते। किं? जरायाः जरसन्न्यतरस्याम्। अतः टाङ्सिंसामिनात् स्याः इति सूत्रं, ङेर्यः इति सूत्रम् इत्यादीनि सूत्राणि आदेशविधायकानि, तानि पूर्वशास्त्रत्वेन परिगण्यन्ते। सपादसप्ताध्याय्यामेव, परन्तु पूर्वशास्त्रत्वं वर्तते। जरायाः जरसन्न्यतरस्याम् इति तु परशास्त्रं वर्तते। समीचीनं। तदेव अत्र कथयति। किं कथयति? इनादीन् बाधित्वा परत्वात् जरस्। एवं खलु कथयति अग्रे व्याख्यातारं पश्यन्तु। इन् या आत् स्या, अर्थात् टा स्थाने इनादेशः टाङ्सिंसामिनात् स्याः इत्यनेन, ङे स्थाने य आदेशः ङेर्य इत्यनेन, ङसि स्थाने आदादेशः ङसि एतद् केन? टाङ्सिंसामिनात् स्याः। ङसः स्थाने स्य आदेशः केन? टाङ्सिंसामिनात् स्याः इत्यनेन एव। कथयति? इत्यादेशान् नुटञ्च परत्वात् बाधित्वा। एवं खलु? तत्र षष्ठीविभक्तेः बहुवचने खलु नुट् विधीयते। तस्मात् रामाणाम् इत्यत्र इत्यादौ सः नुट् विहितः खलु। केन? ह्रस्वनद्यापो नुट्। एवं खलु? तदपि प्रथमे पादे एव वर्तते। सप्तमाध्यायस्य प्रथमपादस्य 54 सूत्रं वर्तते। किं? ह्रस्वनद्यापो नुट्। तदपि पूर्वशास्त्रं वर्तते। कथयति? नुटञ्च बाधित्वा परत्वात् जरसादेशः। नाम बाधित्वा, परत्वात् बाधित्वा जरसादेशः। एवं खलु? नाम अत्र जिज्ञासा एषा जायते। निर्जर इति शब्दात् परतः विद्यमानानां टादीनाम् इनादेशादयः आदौ भवेयुः वा, अथवा निर्जरशब्दे विद्यमानजरशब्दस्य स्थाने जरसादेशः आदौ भवेत् वा इति चेत् तत्र परत्वात्, नाम परशास्त्रस्य बलीयस्त्वात् आदौ जरसादेशः एव भवति। ङे प्रत्यये परतः अपि, ङसि प्रत्यये परतः अपि, टा प्रत्यये परतः अपि, ङे प्रत्यये परतः अपि, ङसि प्रत्यये परतः अपि, ङस् प्रत्यये परतः अपि। एवं खलु? कथयति? ततश्च अदन्तत्वाभावात् इनादयो न भवन्ति इत्यर्थः। सम्यक्। टाङ्सिंसामिनात् स्याः इत्यनेन यदि टा स्थाने इनादेशः कर्तव्यः, तर्हि ततः पूर्वम् अदन्तम् अङ्गम् अपेक्षितं, यथा राम इति भवति। आदादेशायापि अदन्तम् अङ्गम् अपेक्षितं, स्यादेशायापि अदन्तम् अङ्गम् अपेक्षितम्। नुडागमाय षष्ठीविभक्ते बहुवचने अपि अदन्तम् अङ्गम् अपेक्षितम्, अथवा ह्रस्वान्तं। ह्रस्वनद्यापः नुट्, ह्रस्वान्तं नद्यन्तं वा अथवा आबन्तं वा अपेक्षितम्। यदि तु परत्वात् जरस आदौ प्रवृत्तः,
तर्हि अदन्ताङ्गाभावात् तर्हि निर्जरिति अकारान्तः नैव खलु लप्स्यते अस्माकं सविधे। तर्हि तु निर्जरस् इति हलन्तः शब्दः लप्स्यते। निर्जरस् इति हलन्तः शब्दः यदि लब्धः तर्हि तु ततः परतः विद्यमानानां तादीनाम् इनादयः आदेशाः भवितुं नार्हन्ति इत्यर्थः। एवं खलु? अत एव उक्तं ततश्च अदन्तत्वाभावात्, नाम निर्जरशब्दस्य अदन्तत्वं न भवति, सकारान्तत्वम् अधुना भवति, ततः एते आदेशाः भवितुं नार्हन्ति। अतः कथयति, मूले पश्यन्तु, निर्जरसा व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति, निर्जरसे इति कथयति तृतीयैकवचनम्, अर्थात् जरसादेशः आदौ भवति, निर्जरस् टा टा इत्यस्य आ अवशिष्यते, निर्जरसा इति रूपं भवति। सम्यक् एवं किल? अग्रे द्विवचने तु निर्जराभ्याम् इत्येव भविष्यति वा न वा? बहुवचने च निर्जरेभ्यः इत्येव भविष्यति। यतः अजादिप्रत्यये परतः एव जरस् इति आदेशः विकल्पेन उक्तः वर्तते। समीचीनम्। तत्र विकल्पेन उक्तः वर्तते, एकत्र एकं रूप नाम जरसादेश भिन्नं रूपं तु जरसादेशभिन्नरूपाणि तु रामशब्दवदेव भविष्यन्ति, निर्जर इति अकारान्ततया एव भविष्यन्ति। केवलम् अजादिप्रत्ययः यदा यः परतः वर्तते यः, तस्मिन् परतः सत्येव तत्र केवलः जरसादेशः तावदेव। तर्हि कथयति, चतुर्थी एकवचने कथयति निर्जरसे, तर्हि अत्र जरसादेशः आदौ भवति, ङे इत्यस्य ए इति अवशिष्यते, निर्जरसे कथयति व्याख्याता चतुर्थे एकवचनं। तर्हि द्विवचने तु निर्जराभ्यां तावदेव, बहुवचने अपि निर्जरेभ्यः इति तावदेव। यतः तत्र अजादिविभक्तिः परतः नास्ति, भकारादिः अर्थात् हलादिः विभक्तिः परतः अस्ति, अतः जरसादेशो न भवति। सम्यक्। अग्रे गच्छति, निर्जरसः कथयति, अग्रे निर्जरस इति मूले उक्तं खलु, निर्जरसः तत्र कथयति पञ्चम्येकवचने षष्ठ्येकवचने च रूपम् इति। पञ्चमी विभक्तेः षष्ठीविभक्तेः च एकवचने, तर्हि पञ्चमी विभक्तेः एकवचने जरसादेशः आदौ भवति, निर्जरस् अस्, निर्जरसस् सस्य रुत्वविसर्गे सति निर्जरसः इति रूपं भवति। षष्ठ्येकवचने षष्ठीं प्रति अनन्तरं गच्छामः, पञ्चमी विभक्ते द्विवचने जरसादेशो न भवति, तत्र निर्जराभ्याम् इत्येव भवति। बहुवचने निर्जरैः, क्षन्तव्यः, निर्जरेभ्यः, पञ्चमी बहुवचने रामेभ्यः इतिवत् निर्जरेभ्यः इति रूपम्। समीचीनं। षष्ठीविभक्तेः एकवचने अपि कथयति, षष्ठ्येकवचने च रूपं, तत्रापि ङस् अर्थात् असि अर्थात् अस् इति अजादिः परतः भवति, अतः निर्जरसस् सस्य रुत्वविसर्गे सति निर्जरसः इति रूपं भवति। व्याख्याता कथयति, निर्जरसोः निर्जरसां निर्जरसि इत्यपि उदाहार्यम् इति। षष्ठी विभक्तेः द्विवचने ओस् अजादिप्रत्ययः खलु परतः भवति, अतः जरसादेशः भवति, अतः निर्जरसोः, निर्जरस् ओस् निर्जरसोस् सस्य रुत्वविसर्गे सति निर्जरसोः इति रूपं भवति। आमि च परतः निर्जरस् आम् निर्जरसां, तत्रापि जरसादेशे सति निर्जरसां नुड् न भवति, कुतः? ह्रस्वान्तात् ह्रस्वान्तन्नास्ति, नद्यन्तन्नास्ति, आबन्तञ्च नास्ति, निर्जरस् जरसादेशानन्तरम्। अधुना तस्य सकारान्तत्वं वर्तते, अतः नुटपि न भवति। निर्जरस् आम् निर्जरसाम् इति षष्ठीविभक्तेः द्विवचने रूपं भवति। सम्यक्। निर्जरसि सप्तमी विभक्तेः एकवचने ङि प्रत्यय परतः निर्जरस् जरसादेशे सति ङि इत्यस्य इ अवशिष्यते, निर्जरस् इ निर्जरसि इत्यपि उदाहरणं भवति। तर्हि सप्तमी विभक्ते द्विवचने
निर्जरयोः रामयोः इति वत् नैव सप्तमीविभक्तिद्विवचने निर्जरसोः इत्येव सम्यक् यतः ओस् प्रत्ययः भवति खलु सप्तमी द्विवचने अपि अतः निर्जरसोः इत्येव। बहुवचने निर्जरेषु तत्र अजादिविभक्तिः परतः नास्ति अतः रामेषु इति वत् निर्जरेषु इति रूपं भविष्यति। तदेव कथयन्नस्ति पक्ष इति मूले पश्यन्तु पक्षे हलादौ च रामवत् पक्षे इत्यस्य विग्रहं अर्थं कथयति अग्रे स्पष्टतां करोति। किं कथयति नाम जरसादेशाभावपक्षे इत्यर्थः। नाम यस्मिन् पक्षे जरसादेशो न भवति तस्मिन् पक्षे तु रामवतेव रूपाणि भवन्ति। तृतीयाविभक्तेः एकवचने अपि निर्जरेण इत्येव भविष्यति। चतुर्थ्याम् एकवचने निर्जराय, पञ्चम्याम् एकवचने निर्जरात् खलु, षष्ठी एकवचने निर्जरस्य, सर्वत्र रामशब्दवत् निर्जराणाम् इति भविष्यति। नाम यस्मिन् पक्षे तत्र जरसादेशो न भवति इति। हलादौ च नाम जरसादेशपक्षे सत्यपि हलादिविभक्तिः यदि परतः वर्तते तदा अपि तत्र रामपदेव रूपाणि भवन्ति। अतः अजादिप्रत्ययपरतः एव जरसादेशः इत्यर्थः। कथयति भिसः ऐसादेशे निर्जरैः इत्येव रूपं न तु जरसादेशे निर्जरसैः इति। एवं खलु। नाम तत्र तृतीयाविभक्तेः बहुवचने तत्र ऐसादेशः क्रियते खलु, भिसः स्थाने ऐसादेशः। कथयति निर्जरैः इत्येव रूपं, नाम निर्जरैः इत्येव भवति। एवं खलु। आदेशः कृतः ऐस् इति, तदनन्तरं तस्य अजादित्वं लब्धम्, अतः जरसादेशं कुर्मः। एवं खलु। तर्हि निर्जरसैः इति रूपं भवति इति न भवति। कुतः कथयति अदन्तम् अङ्गम् आश्रित्य प्रवृत्तस्य ऐसः, अत्र विशेषः अस्ति तृतीयाविभक्तेः बहुवचने। अदन्तम् अङ्गम् आश्रित्य प्रवृत्तस्य ऐसः, नाम ऐसादेशः कमाश्रित्य प्रवर्तते, अदन्तम् अङ्गम् आश्रित्य खलु। केन सूत्रेण? अतोभिस ऐस् इत्यनेन सूत्रेण। एवं खलु। वा न वा? ऐसः सन्निपातपरिभाषया तद्विघातकजरसादेशनिमित्तत्वायोगात् इति। सन्निपातलक्षणो विधिनिमित्तं तद्विघातस्य इति परिभाषा पठिता खलु अस्माभिः। तत्र सन्निपातलक्षणमादाय सन्निपातलक्षणः विधिः कः वर्तते? ऐसादेशः। एवं खलु। तत्र प्रकृते निर्जर अपि च भिस् अनयोः सन्निपातेन, नाम निर्जर इति अकार अदन्तं यदङ्कं वर्तते तस्य अकारान्तत्वं यद् वर्तते तदादाय खलु ऐस् उत्पन्नः। तर्हि अयम् ऐस् यस्माद् उत्पन्नः, सन्निपातलक्षणविधिः सन्निपातं यं सन्निपातमादाय उत्पन्नः तस्यैव विघातकः न भवति। अतः इदानीम् एषः ऐस् अजादिसम्पन्नः तथापि तस्य सन्निपातस्य विघातकत्वेन जरसादेशं प्रवर्तयितुं न शक्नोति इति भावः। एवं खलु। सन्निपातपरिभाषा च अस्माभिः पूर्वं पठिता, विस्तरेण पठिता। अतः अत्र अस्याः पङ्क्तेः समन्वयनाय न स्यात् क्लेशः इत्येव अहं भावयामि। तर्हि एतावता किं जातं? नाम रामशब्दवदपि रूपाणि भवन्ति निर्जरशब्दस्य, सर्वाणि अपि। रामः रामौ रामः इति वद, निर्जरः निर्जरौ निर्जराः निर्जरं निर्जरौ निर्जरान् इत्येवं रीत्या। परन्तु यत्र यत्र अजादिविभक्तिः परतः वर्तते तत्र तत्र विकल्पेन जरसादेशः भविष्यति। अतः द्विवचने निर्जरौ निर्जरसौ इत्यपि रूपं, बहुवचने प्रथमा बहुवचने निर्जराः निर्जरसः इत्यपि रूपं, द्वितीयाविभक्तेः एकवचने निर्जरम् इत्यपि निर्जरसम् इत्यपि, द्विवचने निर्जरसौ निर्जरौ, बहुवचने निर्जरसः निर्जराम् इत्यपि, तृतीयविभक्तेः एकवचने निर्जरेण निर्जरसे
सम्यक् इति रूपद्वयं। द्विवचने तु निर्जराभ्याम् इत्येव, बहुवचने निर्जरैः इत्येव, तद् अधुनैव सन्निपातपरिभाषया इति पठितम्। एवं किल। ततः चतुर्थीविभक्तेः एकवचने रूपद्वयं, यतः अजादिविभक्तिः परतः वर्तते। निर्जराय निर्जरसे, द्विवचने बहुवचने च तत्र निर्जराभ्यां निर्जरेभ्यः इत्येव। पञ्चमी विभक्तेः एकवचने रूपद्वयं, निर्जरात् निर्जरसः, एवं खलु। द्विवचने तु एकमेव रूपं, निर्जराभ्यां, बहुवचने निर्जरेभ्यः। षष्ठीविभक्तेः एकवचने रूपद्वयं, निर्जरस्य निर्जरसः, द्विवचने रूपद्वयं, निर्जरयोः निर्जरसोः, बहुवचने रूपद्वयं, निर्जराणां निर्जरसां। सप्तमीविभक्तेः एकवचनेपि रूपद्वयं द्वयं, निर्जरसि निर्जरे अथवा निर्जरे निर्जरसि, द्विवचनेपि रूपद्वयं, निर्जरयोः निर्जरसोः, बहुवचने तु एकमेव रूपं, निर्जरेषु। कुतः? अजादिविभक्तिः परतः नास्ति इति एतावता अस्माभिः निर्जरशब्दविषये विशेषः ज्ञातः। अत्र अजादिविभक्तौ परतः विकल्पेन जरसादेशो भवति इत्यर्थः। समीचीनम्। अग्रे विशेषः अस्ति अत्र कश्चन, अस्य अनुसन्धानात्मकं कार्यम् अस्ति किञ्चन भट्टोजीदीक्षितमहोदयस्य, तज्ज्ञातव्यम्। कथयति अग्रे, अथ वृत्तिकृदुपेक्षितं, वृत्तिकृदुत्प्रेक्षितं, वृत्तिकृता उत्प्रेक्षितं, वृत्तिकृदुत्प्रेक्षितं। वृत्तिकृतः नाम, वृत्तिकृतु नाम काशिकाकारः, एवं खलु। तस्य कृते वृत्तिकारः इति एते कथयन्ति। कथयति वृत्तिकृता उत्प्रेक्षितं नाम तत्र उत्प्रेक्षा कृता इत्यर्थः, नाम अनवधानं कृतम्। उत्प्रेक्षा नाम अनवधानं। वृत्तिकृता यत् तत्र उत्प्रेक्षितं मतान्तरं, नाम अनवधानेन यद् मतान्तरम् उक्तं, तद् मतान्तरं दूषयितुम् अनुवदति। तस्य मतान्तरस्य दूषणं कर्तुम् अनुवदति, नाम कथयति। इदानीम् अनुकथनं करोति, नाम सिद्धान्तः सर्वः प्रतिपादितः, तदनन्तरं अन्यस्य विदुषः तत्र दूषणं खण्डनं कर्तुम् अग्रे कथयति। किं कथयति? वृत्तिकृतात्वित्यादिना, मूले पश्यन्तु। वृत्तिकृता तु तस्य अग्रे गति पूर्वविप्रतिषेधेन इत्यादि केचित् इत्यन्तो वृत्तिग्रन्थः, एवं खलु। तत्र मूले पश्यन्तु, पङ्क्तिं पश्यन्तु। वृत्तिकृता तु पूर्वविप्रतिषेधेन इत्यतः आरभ्य, कथयति पूर्वविप्रतिषेधेन इत्यादि केचित् इत्यन्तः वृत्तिग्रन्थः। इत्यादिः इत्यत्र विसर्गः अपेक्षितः वा इति मम भाति। नाम यतः मूले पूर्वविप्रतिषेधन इत्यतः तत्र अर्धविराम न इन्वर्टेड् कोमा आरब्धं खलु, ततः आरभ्य तस्य समाप्तिः इति केचित्, समग्रां पङ्क्तिं पठन्तु, एकवारं पश्यन्तु, इतः मूले आगच्छन्तु। वृत्तिकृता तु इतः अग्रे इन्वर्टेड् कोमा स्टार्ट् यतः भवति, पूर्वविप्रतिषेधेन इनातोः कृतयोः सन्निपातपरिभाषायाः अनित्यत्वमाश्रित्य जरसि कृते निर्जरसिनः निर्जरसात् इति रूपे, न तु निर्जरसा निर्जरसः इति केचित् इत्युक्तं। नाम केचित् एतावत् पर्यन्तं वृत्तिकृतः पङ्क्तिः एषा वर्तते इत्यर्थः। एवं खलु। तस्य अर्थं कथयति, नाम व्याख्यातारं पश्यन्तु। पूर्वविप्रतिषेधेन इत्यादि केचित् इत्यन्तो वृत्तिग्रन्थः, नाम इत्यतः आरभ्य केचित् इत्येतावत् पर्यन्तं तत्र वृत्तिग्रन्थस्य पङ्क्तिः अस्ति एषा, या दीक्षितेन मूले उद्धृता वर्तते इत्यर्थः। पूर्वविप्रतिषेधेन इत्यतः आरभ्य डैश् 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 केचित् एतावत् पर्यन्तं, खलु।
कथयति किं वृत्तिकृता तस्य अर्थं कथयति वृत्तिकृता तु इनातोः कृतयोः नाम अस्माभिः किं कृतं पूर्वम् अस्माभिः तु तत्र इनादयः ये आदेशाः वर्तन्ते इन् आत् स्य य ङेर्यः इत्यनेन नाम तेन भवन्ति कुतः परत्वादादौ जरसादेशः भवति अतः अदन्तत्वमेव तस्य अङ्गस्य तत्र तिष्ठति अतः कारणात् तत्र इनादयः आदेशाः अपि न भवन्ति इति खलु प्रतिपादितम् परन्तु काशिकाकारः किं कथयति तत्र अथवा वृत्तिकारः किं कथयति तत्र अपि च वृत्तिकृत् नाम वृत्तिं कृतवान् इति वृत्तिकृत् अथवा वृत्तिग्रन्थं रचितवान् यः सः वृत्तिकृत् इत्युच्यते भाष्यकृत् सूत्रकृत् भूतार्थे अपि यत्र क्वित् प्रत्ययः भवति अग्रे पठिष्यते तत् तकारः तु यः अन्ते श्रूयते सः तुकागमः तुकागमभूतः भवति तत्सर्वमपि अस्माभिः अग्रे पठिष्यते समीचीनं तर्हि किमुक्तं वृत्तिकृता तु इनातोः कृतयोः जरसि कृते नाम आदौ सः इनादेशं वा आदादेशं वा यादेशं वा स्यादेशं वा तस्यां विभक्तौ करोति न सः न करोति परन्तु केचन तथा कथयन्ति तत् सः कथयति कृतयोः जरसि कृते निर्जरसिनः नाम आदौ इनादेशः कृतः तृतीयाविभक्तेः एकवचने टा स्थाने तदनन्तरं जरसादेशः कृतः अतः निर्जरसिन इति रूपं साधितम् निर्जरसिनः निरजरसादिति रूपं पञ्चमीविभक्तेः एकवचने तत्र ङसि स्थाने आदादेशः आदौ कृतः तदनन्तरं तेन जरसादेशः कृतः अतः निरजरसात् इति रूपं न तु निरजरसः यथा अस्माभिः पूर्वं साधयित्वा आगतं तद्वत् निरजरसः इति रूपं न इति केचिदित्युक्तम् इत्यन्वयः नाम इति केचित् कथयन्ति इत्युक्तं क्व वृत्तिग्रन्थे नाम काशिकायाम् इति एवं खलु कथयति अग्रे नाम एतावता बुद्धौ इदं तु अत्र अवश्यं स्थापयन्तु नाम कौमुदीकारेण तत्र किमुक्तं भोः अत्र इनादयः ये आदेशाः वर्तन्ते इनादेशः आदादेशः इत्यादयः एतेषां पूर्वशास्त्रत्वं वर्तते जरसादेशस्य तु परशास्त्रत्वं वर्तते अतः परशास्त्रमेव आदौ प्रवर्तते जरसादेशः एव आदौ प्रवर्तते जरसादेशस्तु यदि आदौ प्रवृत्तः तर्हि तु तस्य अकारान्ताङ्गाभावात् निर्जरशब्दस्य सकारान्ताङ्गत्वे सति च अधुना एते इनादयः आदेशाः न भवन्ति अतः निर्जरसः इत्यादीनि रूपाणि एव भवन्ति परन्तु वृत्तिकारः तु किम् उक्तवान् केषाञ्चित् अन्येषां मतम् उक्तवान् सः किं यत् अत्र इनादेशः आदौ भवति आदादेशः आदौ भवति तदनन्तरम् अत्र नाम तृतीयादिषु विभक्तिषु तदनन्तरम् अत्र जरसादेशः भवति अतः निर्जरस इन निर्जरसि न निर्जरस् आत् निर्जरसात् इत्यादीनि रूपाणि अपि भवन्ति इति कथयति सः इत्यादि रूपाणि भवन्ति इति कथयति सः तत्र कथयति ननु इनादेशम् आदादेशं च परत्वात् बाधित्वा जरसि कृते एवं खलु तदेव खलु अस्माभिः कृतं परत्वादादौ अस्माभिः जरसादेश एव खलु कृतः जरसि कृते अदन्तत्वाभावात् तर्हि अदन्तत्वमेव तत्र न तिष्ठति खलु यः आक्षेपः अथवा या स्थितिः अस्माभिः पूर्वं दृष्टा अत एव खलु तत्र अस्माभिः इनादयः आदेशाः न खलु कृताः कथयति जरसि कृते अदन्तत्वाभावात् कथम् इनातौ स्यातां तर्हि अदन्तत्वमेव तस्य न भवति तर्हि इनातौ एतौ आदेशौ कथं वा स्याताम् इत्यतः अतः तत्र वृत्तिकारेण अन्येषां मतं यत् पुरस्कृत्य प्रतिपादितं वर्तते तद् मतं पुरस्कृत्य इदानीम् अत्र अग्रे वक्ष्यते
नाम कथं वृत्तिकारः एतत् सर्वं कथयति, यद्यपि तस्य अग्रे खण्डनं करिष्यते, परन्तु एतत् पक्षप्रतिपादनपूर्वकं तस्य खण्डनश्रवणपूर्वकं च वयम् इदानीम् अग्रिमे पाठे अग्रिमं विषयं पठामः। सद्यः एतं पाठं वयम् अत्रैव उपसंहरन्तः स्मः। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे एषः पञ्चचत्वारिंशः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।